महामन्त्रं किञ्चिन्मणिकटकनादैर्मृदुजपं क्षिपं दिक्षु स्वच्छं नखरुचिमयं भास्मररजः नतानां कामाक्षि प्रकृतिपटुरच्छाट्य ममता पिशाचिं पातोऽयं प्रकटयति ते मातृगदशाम् उदिते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रं कामाक्षि प्रकटमनुरागं विदधति सितेनाच्छान्द्याङ्गं न करचिपटेनाघ्रयुगली पुरन्ध्री ते माता स्वयमभिचरत्येव हृदयं दिनारम्भः सम्पन्नलिनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशिशिनश्चकास्ति त्वत्पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्री परिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रधनपटु कामाक्षि पदवीं पदं ते पातङ्गीं परिकलयते पर्वतसुते शनैस्तीर्वा मोहां बुद्धिमदसमारूढुमनसः क्रमात् कैवल्याख्यां सुकृतसुलभां सौधवलभीं लभं ते निःश्रेणीमिव झटिति कामाक्षि चरणं पुनश्चर्याभिस्ते पुरमथनसीमं तिनिजनाः।